मन्दस्मितशतकं बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्चिदे देहिनां कन्दर्प आगमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाच्या घनसारपुञ्जरजसे कामद्रुहचक्षुषां मन्दारस्तबकप्रभा मदमुषे मन्दस्मितज्योतिषे सद्रीचे नवमल्लिका सुमनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमघसां नैसर्गिकाय द्विषे सर्दुन्यासकयुद्वने हिमरुचेः अर्धासनाद्यासिने कामाक्ष्यास्मितमन्दरी धवलिमा अद्वैताय तस्मै नमः कर्पूरद्युतिचातुरीम् अतितराम् अल्पीयसीं कुर्वती दौर्भाग्य उदयमेव संविदधति दौषाकरीणां तुषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मित अंशुलगरी कामप्रसूः अस्तु मे या पीनस्तनमण्डलोपरिलसत्कर्पूरलेपायते या नीलईक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनी तरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्भतश्वेति मां येषां सन्ततमारुरुच्छति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुः अपि असुलभाम् अन्तेव सत्प्रक्रियां कामाक्ष्या ममतां हरन्तु मम ते हासत्विषाम् अङ्कुराः आशासीमसु सन्ततं विदधति नैषाकरीं व्याक्रियां काशानामभिमानभङ्गकलना कौशल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष क्लेश अपायकरी चकास्तिलगरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोः जगत्त्रय जयप्राकट्यमुद्रानिधेः यस्याः चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षिते शम्भोः या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिणी कृतमृदुस्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कशुषमां कण्ठस्थली चुम्बिनीं कामाक्ष्यास्मितकन्दली भवतु सा कल्याणसन्दोहिनी जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मत्नातु कामाक्षि मे श्वेता अपि प्रकटं निशाकररुचां मालिन्यम् आतन्वती शीतापि स्मरपावकं पशुपतेः सन्दुक्षयन्ती सदा स्वाभाव्यात् अधर आश्रितापि नमताम् उच्चैर्दिशन्तीं गतिं कामाक्षी स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा वक्त्रश्रीसरसी जले तरलित ब्रूवल्लिको कल्लोलिते कालिं न ददति कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्र अमलपुण्डरीककुहना पाण्डित्यमा बिभ्रति कामाक्ष्यास्मितचातुरी मम मनः कातर्यम् उन्मूलयेत् नित्यं बाधितबन्धुजीवम् अधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमपि आश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुह्यन्ति तमसे मुहुः कुमुदिनी साहाय्यमा बिभ्रती यान्ति चन्द्रकिशोर शेखरवपुः सौदाङ्गणे प्रेङ्कणं
ज्ञानाम्बोनिधि वीचिकासु मनसां कूलं कषां कुर्वती कामाक्ष्यास्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातु कर्दमरुचा कल्माषतां बिभ्रती हंसौगैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षो जन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते खम्बोः वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसृमरा मूर्ता प्रसादा इव वाक्पीयूषकणा इव त्रिपदगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे मौक्तिकहरा यष्टिकिरणव्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्कत्प्रसूनायिता कामाक्षी स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिव उपरि प्रचलितकनासाग्रमुक्ता मणिः येषां दीन इव अधिकण्ठमयते हारकरालम्बनम् येषां बन्धुरिव ओष्ठयोः अरुणिमा दत्ते स्वयं रञ्जनं कामाक्ष्या प्रभवन्तु ते मम शिव उल्लासाय हासाङ्कुराः या जाड्या अम्बुनिधिं शिनोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्र उत्सवम् बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षी स्मितमञ्जरी तव कथं ज्योत्स्ना इति असौ कीर्त्यते आरूढारभसात्पुरगपुररिपोः आश्लेषण उपक्रमे या ते मातः उपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठं वेपयति भ्रुवौ कुटिलयति आनम्रयति आननम् तां वन्दे मृदुहासपूरसुषमां कामाक्षि कामप्रदे एकाम्रनाथप्रिये वक्त्रेन्दोः तव चन्द्रिका स्मितरुचिः वल्गुस्फुरन्ति सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्ठद्युमणिप्रभासु अपि च यद्बिभ्वोकम् आलम्बते सादृश्यं कलशाम्बुदेहे वहति यत्कामाक्षि मन्दस्मितं शोभाम् ओष्ठरुचा अम्बविद्रुमभवं एतद्विदां ब्रूमहे एकस्माद् उदितं पुरा किल पपौ सद्यः पुराणपुमान् एतन्मध्य समुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चला स्मितरुच कामाक्षि ते कोमलाः सन्ध्यादीदितिः अञ्जिता इव मुहुः सान्द्र अधरज्योतिष व्यालोल अमल शारदा अभ्रशकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रात् इतं मातस्ते सख पीठभीतिमयतां मन्दस्मितैर्मञ्जुळैः किं च इयं तु बिदा अस्ति दोहनवशात् एकं तु सञ्जायते कामाक्षि स्वयम् अर्तितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैः अमृतैर्जगज्जननिते कान्तैश्च चन्द्रातपैः मुक्ताहारगुणैः मृणाल वलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविदये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरे माध्वीजरी शीतला मन्दारस्तबकायते जननिते मन्दस्मित अंशुच्छटा
यस्या वर्धयितुं मुहुः विकसनं कामाक्षि कामद्रुगः बल्गुर्भीक्षणविभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयतु आशु मे पुल्लन्मल्लिपिनद्द हल्लकमयी मालेव या पेशला श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुः लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारा रसम् आश्चर्यं शिशिरीकरोति जगदीश्च आलोक्य च येनाम् अहो कामं केलति नीलकण्ठहृदयं कौतूहल आन्दोलितम् प्रेङ्गत्प्रौढकटाक्षकुञ्जकुहरेषु गुच्छायितं वक्त्रेन्दुच्छविसिन्धुवीचिनिचये फेन प्रतानायितं नैरन्तर्यविजृम्भितस्तनतटे नैचोळपट्टायितं कालुष्ये कबलीकरोतु मम ते कामाक्षि मन्दस्मितं पीयूषं तव मन्तरस्मितमिति व्यथायेव सा अभिप्रता कामाक्षी ध्रुवम् ईदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कथालवं न सकते मत्नाति मन्दाकिनी इन्दुं निन्दति कीर्तिते अपि कलशी पातोदिम् ईष्यायते विश्वेषां नयन उत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातः मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आखिं जातमनेन हाससुषमाम् आलोक्य कामाक्षिते कालङ्कीम् अवलम्बते खलु दशां कल्माषहीनो अपि असौ चेतशीतलयन्तु नख पशुपतेः आनन्दजीवातवोः नम्राणां नयन चन्द्रातप उपक्रमाः संसाराख्य सरोरुह आकर कलीकारे तुषार उत्कराः कामाक्षी स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौगाख्यम् आख्यतमः कचाकचिकरान् कामाक्षि संचिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवनक्षेमङ्करान् अङ्कुरान् ये वक्त्रं शिशिर श्रियः विकसितं चन्द्रातपाम्बोरुह द्वेष उद्दोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युः नखकलशैलराजतनये कुलशैलराजतनये कूलङ्कषं मङ्गलं कुन्दस्पर्धन चुञ्चुवः तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्ति ईश्वरं कर्पूरप्रकरा इव प्रसृमराः पुंसाम् असाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षी स्मितकन्दलेन कलुषस्फोटक्रियाचुञ्चुना कारुण्य अमृतवीचिका विहरण प्राचुर्यदुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनप्रचलितो नैषाकरश्रीकरः किञ्चित् क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्वोको अपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्म अर्क निसर्ग कर्कश महस्सम्पर्कतप्तमिलत् पङ्कं शङ्कर वल्लभे मम मनः काञ्चीपुर अलङ्क्रिये अम्ब त्वन्मृदुलस्मित अमृतरसे मङ्क्त्वा विधूय व्यथा
आनन्दोदय सौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणां नगराजशेखरसुतेन कालयानां पुरः कामाक्षी त्वरया विपत्प्रशमने कारुण्यधारा किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहासयेव तनुते नाते सुधाशीतलः कामाक्षी प्रथमान विभ्रमनिधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषं यं द्रष्टुं विहिते करग्रह उमे शम्भुः त्रपामीलितं स्वैरं कारयति स्म विनोदानन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैः असुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशङ्क्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीपयुवते मन्दस्मितश्रीरियं ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलं हंसैरेव शरद्विकाससमये व्याकोचमम्बोरुहं स्वच्छैरेव विकस्वरैः उडुगणैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मितै तव मुखं पुष्णाति शोभावरम् स्मानग्रन्थिविदुन्तुदेन रभसात् आस्वाद्यमाने नव प्रेम आडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्यस्मितचन्द्रिकां मुहुरिमाम् उन्मीलनं जग्मुषी चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यातुषाम् अङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कम् अङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्धामया शुण्डया सूनुस्ते बिसशङ्कया आशुकुहना दान्तावळग्रामिणीः गाढ आश्लेषविमर्दसम्भ्रमवशाद् उद्दाममुक्ता गुण प्रालम्बे कुचकुम्भयोः विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे केलतु कामकोटिहृदये स्वचासि स्मितां शुच्छटाः मन्दारे तव मन्तरस्मितरुचः मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रेषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथम् ईदृशी गिरिसुधे अशुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्माद् अन्येतादृशी कामाक्षि स्मितमञ्जरी तव वचः ये तव वचः वैदग्ध्यम् उल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकाम्रेष कुटुम्बिनी प्रतिपदं यस्या प्रभासङ्गमे वक्षोज अम्बुरुहे नते रचयतः काचिद्दशां कौड्मली आस्य अम्बोरुहम् अम्ब किं च शनकैः आलम्बते पुल्लताम् आस्तीर्ण अदरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणी कन्दलत्स्मरशरज्ज्वाल आवलीं व्यञ्जति निन्दन्ति घनसारहारवलय ज्योत्स्ना मृणालानि ते कामाक्षि स्मितचातुरी विरगिणी रीतिं जगाह इतरा सूर्य आलोकविदौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी
निर्यान्ति वदन अरविन्दकुहरात् निर्धूतजाड्या नृणां श्रीकामाक्षी तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युः अमीकुबोध घटनाम् अस्मत् मनोमातिनीं श्रीकामाक्षी शिवङ्करः तव शिवे श्रीमन्दहासाङ्कुराः एतन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामिणी कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुताडम्बरम् प्रेङ्कन्तः शरदम्बुदा इव शनैः प्रेम अनिलै प्रेरिताः मज्जन्तः मदन अरिकण्ठसुषमा सिन्धौ मुहुर्मन्तरम् श्रीकामाक्षि तव स्मित अंशुनिकराः श्यामायमानश्रियः नील अम्बोदर नैपुणीं ततयितः निर्निद्रयन्ति अञ्जसा व्यापारं चतुरानन एकविहृतौ व्याकुर्वती रुद्राक्षग्रहणं महेशि सततं वाग्मूर्मिकल्लोलिता उत्पुल्लं धवल अरविन्दमदरीकृत्य स्फुरन्ति सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण मघसा कल्माशयति आननं श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपिते आलिङ्गति अपि अतिपीवरं सनतटी बिम्बादरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसः धैर्यं दुनीत इतरां वैषद्येन च विश्वतापहरणक्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सव उत्पादने कामाक्षी स्मितकन्दलैः तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्ना असौ जलराशिपोषणतया दूष्यां प्रपन्ना दशां लावण्य अम्बुजिनी मृणालवलयैः शृङ्गार गन्धद्विप ग्रामण्यश्रुतिचामरैर्तरुणिम स्वराज्य तेजोङ्कुरैः आनन्द अमृतसिन्धुवीचिपृषितैः आस्य अब्जहंसैः तव श्रीकामाक्षी मतान मन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटां छञ्चशोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यमुपैति शङ्कर जटाकान्तार वाटीपतत् स्वर्वापि पयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुळा सत्नाम एकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरात् अनुग्रहतरोः उत्पत्स्यमानं फलं प्रातं येन विकस्वरा कुसुमवत् प्रागल्भ्यम् अभ्येयुषी कामाक्षी स्मितचातुरी तव मम क्षेमङ्करी कल्पताम् दानुष्काग्रसरस्य लोलकुटिलभ्रूलेखया बिभ्रतः लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननि ते कामाक्षि हासस्वयं वल्गुर्बिभ्रम भूभृतः वितनुते सेनापतिप्रक्रिया यत्नाकं न अकम्पत कालकूटकबलीकारे चुचुम्बेन यत् ग्लान्या चक्षुषी रूषित अनलशिके रुद्रस्य तत्तादृशं चेतः यत्प्रसवं स्मरज्वरशिखिज्वालेन लेलिह्यते तत्कामाक्षी तव स्मित अंशुकणिका खेलाभवं प्राभवम् संभिन्ना इव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षी स्फुरिता तव स्मितरुचि कालाञ्जनस्पर्धिन्या काళिम्ना कचरोचिषां व्यतिकरे काचिद्दशाम् अश्नुते जानीमः जगद् ईश्वर प्रणयिनी
त्वन्मन्दहासप्रभां श्रीकामाक्षी सरोजिनीम् अभिनवां येषा यतः सर्वदा आस्येन्दोः अवलोकने पशुपतेः अभ्येति सम्पुल्लता तन्द्रालुः तद् अभाव एव तनुते तद्वैपरीत्यक्रमं यान्ति लोहिति मानम् अभ्रतटिनी धातुच्चटा कर्दमैः भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षी स्मितरोचिषा समदृशाम् आरोढुम् आकाङ्क्षते श्रीकामाक्षी मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरः गच्छेत् यथा तिग्मतां शीतिं देवि तथा यथा हिमजलं सन्तापमुद्रास्पतं श्वेतं किं च तथा यथा मलिनतां दत्ते च मुक्ता मणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रापतपं सन्ततमामनन्ति अमलता तल्लक्षणं लक्ष्यते अस्माकं न दुनोति तापम् अधिकं दूनोति नापि अन्तरं यन्न असौ विदुनोति तापम् अधिकं न अभ्यन्तरं मानसम् द्वान्तं तत् खलु दुःखिनः वयम् अमी केन इति नो विद्महे नम्रस्य प्रणयप्ररोहकलहच्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेण ते बन्धूकप्रसवश्रियं जितवतः ब्रह्मीयसी तादृशी बिम्बोष्ठस्य रुचिं निरस्य हसितज्योत्स्ना वयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीति निष्पादिनी भूयो दूरत एव दूतमरुतः तत्पालनं तन्वतीम् उद्भूतस्य जलान्तरात् अविरतं तद्दूरतां जग्मुषी कामाक्षी स्मितमञ्जरी तव कथं कम्बोः तुलाम् अश्नुते श्रीकामाक्षी तव स्मितद्युतिजरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मान्या जगन्मण्डले लोकं हासयितुं किमर्थम् अनिशं प्राकाशयम् आतन्वते मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः क्षीर अब्देहे अपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षीवलक्षिम उदयनिदेः किञ्चिद्विदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्यो अपि ददाति असौ तु सततं लक्ष्मीं च वागीश्वरी श्रीकाञ्चीपुररत्नदीपकलिगे तान्येव मेनात्मजे शाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपटैः नित्यं यानि तव स्मित इन्दुमहसाम् आस्वादम् आतन्वते शैत्यप्रक्रमम् आश्रितोऽपि नमतां जाड्यप्रतां दूनयन् रागव्यञ्जनपेशलः अपि गिरिजे वैमल्यमुल्लासयन् आलापपुरःसरो अपि सततं वाचम्यमान् प्रीणयन् कामाक्षी स्मितरोचिषां तव उल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेकला मुखरितं लीलागतं मन्तरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्ति अञ्जसा श्रीकामाक्षी तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षी मनोज्ञमन्दगसितज्योतिष्प्ररोहे तव
स्वीतश्वेतिम सार्वभौमसरणि प्रागल्भ्यमभ्ययुषी चन्द्रो अयं युवराजतां कलयते चेटीदुरं चन्द्रिका शुद्धा सा च सुधाजरी सगचरी साधर्म्यम् आलम्बते ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाचिरोचिष्णुना सन्तापो अपि निवार्यते नवमचः यप्राचुर्यम् अङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्या एव सन्दुच्यते ज्योत्स्ना रोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते त्वक्षत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाच्याः स्मितदीदितेः विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षि मम चिनोतु ममता वैचक्षणीम् अक्षयां यद्भीत्या एव निलीयते हिमकरः मेघोदरे शुक्तिकाः गर्भे मौक्तिकमण्डली चरसरसि मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत् मारद्रोहिणि पूरुषे सखभुवं प्रेमाकुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत् कामाक्षी स्मितमञ्जसा तव कथं कारं मया कथ्यते संक्रुद्धद्विजराज कोऽपि अविरतं कुर्वन् द्विजैर्सङ्गमं वाणी पद्धति दूरगो अपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मित अमृतरस स्यन्दो मयि स्पन्दताम् श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्कुरप्रक्रमं नित्यं यप्रकटीकरोति सगजाम् उन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानिता तन्मूर्ध्नासुरनिम्नगां च कलिकां इन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवः ये शैत्यमुद्राकराः ये वैषद्यदशाविशेषसुभगाः ते मन्दहासाकुराः कामाक्षा सगजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्बनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाच्याः मृदुलस्मित अंशुनिकराः दाक्षान्तके वीक्षणां मन्दाक्षग्रहिला किमद्युतिमयूका चेपदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुडद्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपदं निरीक्षितुमपि प्रक्षालयेयुः मनः जात्या शीतलानि मधुराणि ये तानि पूतानि ते गङ्गानीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येन पङ्कपरम्परामलिनिताम् एकाम्रनाथप्रिये प्रज्ञानात् सुतरां मदीयदिशनां प्रक्षालयन्तु क्षणात् अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाकुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे इन्दुं नाकदुनीं च शेखरयते मालां च दत्ते नवैः वैकुण्ठैः अवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलति प्रियस्य वदन आलोके सम आभाषणे श्लक्ष्णे कुड्मलति प्ररूढपुलके आश्लेषणे पुल्लति किं त्रैस्रोतसम् अम्बिके परिणतं स्रोतश्चतुर्थं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्वित् निकटं गिरो मधुरिमा
अभ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम् भूषा वक्त्रसरोरुहस्य सकजा वाचां सखी शाश्वती नीवी विभ्रमसन्ततेः पशुपते सौदीदृशा पारणा जीवातुः मदनश्रियः शशिरुचेः उच्चाटनी देवता श्रीकामाक्षी गिराम् अभूमिम् अयते हासप्रभा मञ्जरी पुंभिः निर्मलमानसैः विदधते मैत्रीरसं निर्मलं लब्ध्वा कर्मलयं च निर्मलतमां कीर्तिं लभन्त इतरां मुक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावकाः सेवकाः तत्कामाक्षी तव स्मितस्य कलया नैर्मल्यसीमानि देहे आकर्षयन्नयनानि नाकिसदसां शैत्येन संस्तम्भयन् इन्दुं किं च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयान् हिंसन् संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षी मदीयमानसतमो विद्वेषणे चेष्टतां क्षेपी यच्छपयन्तु कल्मषभयानि अस्माकम् अल्पस्मित ज्योतिः मण्डलचङ्क्रमाः तव शिवे कामाक्षि रोचिष्णवः पीडाकर्मट कर्म घर्मसमय व्यापारतापानल श्रीपाताः नवहर्षवर्षणा सुधास्रोतस्विनी शीकराः श्रीकामाक्षी तव स्मित ऐन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मना प्रातिभं दौर्गत्यप्रसाराः तमपटली कासाद् धर्म्यम् आबिभ्रते सर्वं कैरवसाहचर्य पदवीरीत्यां विदत्ते परं मन्दारादिषु मन्मथ अरिमहिषे प्राकाश्य रीतिं निजां कादाचित् कथया विशङ्क्य बहुशः वैषद्यमुद्रा गुणः श्रीकामाक्षि तदीय सङ्गमकला मन्दीभवत् कौतुकः सातत्येन तव स्मिते वितनुते स्वैर आसना वासनाम् इन्दाने भव वीतिहोत्र निवगे कर्मौगचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातः मां परिषिञ्च किञ्चित् अमलैः पीयूषवर्षैरिव श्रीकामाक्षी तव स्मितिद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रकेलनजुषः शृङ्गारमुद्रा सखी लीलाजातरते सुखेन नियमस्नानाय मेनात्मजे श्रीकामाक्षि सुधामयी वशिशिरा स्रोतस्विनी तावकी गाढ आनन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मित अमरधुनि कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मथ लोलेषु येषु स्फुटं प्रेम इन्दु प्रतिबिम्बितः वितनुते कौतूहलं दुर्जटेः चेतक्षीरपयोधिमन्तन छलद्रागाख्यं मन्थाचल क्षोभव्यापृतिसम्भवां जननिते मन्दस्मितश्रीसुधां स्वादमुदीत कौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षी निरन्तरं परिणमति आनन्दवीचिमयी आलोके तव पञ्चसायकरिपोः उद्दामकौतूहल प्रेङ्कत्मारुतघट्टनप्रचलितादानन्द दुग्धाम्बुदेः काचिद् वीचिः उदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वराः स्मितं इति व्याकुर्वते सर्वदा सूक्तिः शीलयते किम् अद्रितनये मन्दस्मितात्ते मुहुः माधुर्य आगमसम्प्रदायम् अथवा सूक्तेनु
मन्दस्मितम् इत्थं कामपि गागते मम मनः सन्दोहमार्गभ्रमी श्रीकामाक्षी न पारमार्थ्यसरणिस्फूर्तौ निदत्ते पदम् क्रीडालोलकृपा सरोरुगमुखी सौदाङ्गणेभ्यः कवी श्रेणी वाक्परिपाटिका अमृतजरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवीं सिंहासनेभ्यस्तव श्रीकामाक्षी मनोज्ञमन्दगसितज्योतिष्कणेभ्यः नमः आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन् आरभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविं कामाक्षा मृदुलस्मित अंशुलगरी ज्योत्स्नाव वयस्यान्वितं ज्योत्स्नावयस्यान्विताः आरोहति अपवर्गसौधवलभीम् आनन्दवीचि मयि इमां पञ्चशतीव्यस्तु नित्यं भक्तियुतः पठेत् श्रीकामाक्षी भवेत् तस्य प्रसन्ना च वरप्रदा श्रीकाञ्चीनगरी कामकोटिपीठाधिपप्रभुः जीया जगद्गुरुः स एष श्रीमूकेन्द्रः सरस्वती इति मन्दस्मितशतकं सम्पूर्णम्।